महाभारते कर्णस्य नामं वयं सर्वे जानीमः। सः दानशूरः वीरः इति प्रसिद्धः आसीत्। सः एतत् बिरुदं कथं प्राप्तवान् इति वयं सर्वे ज्ञातुं प्रयत्नं कुर्मः। एतस्य विषयं नाटकरूपेण दर्शयितुं मैथिलीगणस्य पञ्चमी कक्षा बालाः सन्नद्धाः सन्ति। दानशूरः कर्णः नाटकं पश्यामः। नमस्काराः। कर्णस्य दानविषये सर्वे वयं जानीमः एव। देहि इति आगतं जनं सः नास्ति इति उक्त्वा न प्रतिप्रेषयति स्म। यद्यपि धर्मराजः धर्मपालने अतीव श्रेष्ठः, तथापि दानविषये तु कर्णः एव अतीव श्रेष्ठतरः। तत् कथम् इति इदानीं नाटके पश्यामः। अहं धर्मेण राज्यपालनं कर्तुं प्रयत्नं कुर्वन्नस्मि। भगवन् भवतः कृपया सर्वं सम्यक् चलति। मम अनुजाः धर्ममार्गे एव सन्ति। धर्मराज, धर्मपालने भवतः अपेक्षया श्रेष्ठः कोऽपि नास्ति। तथापि दानविषये तु कर्णः एव श्रेष्ठः अस्ति। भवान् यत्किमपि करोति चेदपि कर्णः एव दानं कर्तुं न शक्नोति। किमर्थं देव? कोऽपि याचकः धर्मेण याचनं करोति चेत् नास्ति इति न वदामि। महाराज, काचित् महिला आगता। सा दानं पृच्छति। अन्तः प्रेषयामि वा? अवश्यं प्रेषयतु। यदि शक्यं निश्चयेन दानं करोमि। जयतु महाराज। मम पतिः यागं कर्तुम् इच्छति, अतः चन्दनकाष्ठः अपेक्षते। मया सर्वत्र पृष्टं, परन्तु अस्मिन् वर्षे चन्दनकाष्ठस्य अभावः अस्ति इति आपणिकाः उक्तवन्तः। चिन्ता मास्तु, अहं दापयामि। कः कोऽत्र भोः? अयमस्मि महाराज, आज्ञापयतु। राज्ये अन्यराज्ये च अन्विष्यन्तु, व्यवस्था भवेत्। अस्तु महाराज। धन्या अस्मि महाराज। महाराज, राज्ये सर्वत्र चन्दनकाष्ठस्य अन्वेषणं कृतवन्तः, परन्तु न लब्धम्। कृष्ण, पश्यतु, दानार्थं प्रामाणिकप्रयत्नः मया कृतः। भवान् तु किमपि कर्तुं न शक्नोति। सेवक, तं वदतु, कर्णस्य गृहं गत्वा दानं पृच्छतु इति। दानं स्वीकृत्य आगमनसमये धर्मराजं मिलित्वा गच्छतु इत्यपि सूचयतु। अस्तु भगवन्। महाराज, मम पतिः यज्ञं कर्तुम् इच्छति। चन्दनकाष्ठस्य अभावः अस्ति, कृपया ददातु। एवं वा? अवश्यं। कः कोऽत्र भोः? चन्दनकाष्ठं कुतश्चित् आनयतु शीघ्रम्। महाराज, अस्मिन् वर्षे चन्दनकाष्ठस्य अभावः अस्ति इति श्रूयते। मया सर्वत्र अन्वेषणं कृतं, परन्तु न लब्धम्। एवं वा? गृहमागता याचिका रिक्तहस्तेन न प्रेषणीया। किं करोमि? भवतु, एवं करोमि। स्वीकरोतु। धन्यवादाः महाराज, धन्या अस्मि। महाराज, प्रणमामि। मया चन्दनकाष्ठाः प्राप्ताः। महदाश्चर्यं। कथं प्राप्तवती?
कर्णः दत्तवान् महाराज। कुत्र प्राप्ताः तेन काष्ठाः? तेनापि न प्राप्ताः। सः स्वस्य मञ्चस्य पादान् कर्तयित्वा एतान् काष्ठान् दत्तवान्। साधयामि महाराज। अहो, इदानीं मया दाने कर्णस्य श्रेष्ठता अवगता। मम गृहे अपि चन्दनकाष्ठस्य मञ्चः आसीत्, परन्तु ततः दानं कर्तुं मम बुद्धिः न प्रवृत्ता। दृष्टवन्तः खलु कर्णस्य दानस्य श्रेष्ठत्वं। प्राणाः गच्छन्ति चेदपि कर्णः न बिभेति स्म। स्वशरीरस्य अपाये अपि सः दानं कृतवान्। तत्कथम् इति कुतूहलम् अस्ति वा? अग्रे पश्यामः। भोः कर्ण, महतां भिक्षां याचे। प्रातः काले कश्चन याचकः समागतः। मम भाग्यमिदं। युद्धसमये अपि दानस्य अवसरः लब्धः। भिक्षां देहि। किमिच्छसि त्वं? 100 धेनुः ददामि वा? तेन किं प्रयोजनं? दुग्धं लभ्यते, तत् पिबामि तावदेव। तर्हि गजान् ददामि वा? निर्धनः अहं, कथं गजान् पालयामि? तद् मास्तु। तर्हि बहु धनं ददामि वा? तदपि मास्तु। धनं प्राप्य कस्यापि जनस्य तृप्तिः इति न भवति। तर्हि किमिच्छसि वदतु? अहं तु भवतः कवचकुण्डलम् इच्छामि। कर्ण, न ददातु। एतेन भवतः एव नाशः भविष्यति। कः भवान्? किमर्थं पुण्ये कर्मणि बाधं जनयति? अहं भवतः पिता सूर्यः। भवतः रक्षणार्थम् एतत् कवचकुण्डलं जन्मतः एव अस्ति। तस्य त्यागेन भवतः नाशः भविष्यति। न, अहं दानात् कदापि विमुखः न भवामि। शृणु मे वचनम्। अयम् इन्द्रः एव स्वपुत्रस्य अर्जुनस्य रक्षणाय आगतवान् अस्ति। दानं न करोतु, एतद् वञ्चनम् अस्ति। अहं मम जीवनमेव दानरूपेण दातुं सिद्धः। अयं मम दृढः निर्णयः। यथेच्छसि तथा कुरु। तव शुभं भवतु। श्रीमन् स्वीकरोतु। स्वीकृतवान् अस्मि। भवान् निशांसे प्राप्नोतु। धन्योऽस्मि विप्रोत्तमा। दृष्टवन्तः खलु कर्णस्य दानशूरताम्। एवं जन्मना आगतं कवचकुण्डलं दानरूपेण दत्त्वा कर्णः युद्धरङ्गे स्वप्राणान् त्यक्तवान्। अत एव दानविषये कर्णस्य कथाः प्रचलिताः सन्ति। दाने कर्णः आदर्शः विद्यते। धन्यवादाः। नाटके भागं गृहीतवन्तः बालाः प्रणेत्री, दिया, आद्यश्री, रचिता, लक्ष्मीनारायणः, श्रीवत्सः, समर्थः, स्वरूपः, शङ्करः, धविन्स्कन्दः, निश्चलः, उत्पलः। धन्यवादः। ಈ ನಾಟಕದ ನಿರ್ದೇಶಕರು ಚೈತ್ರಾ ಭಗಿನಿ, ಅನುರಾಧ ಭಗಿನಿ. ನೋಡಿದ್ರಲ್ವಾ, ಕರ್ಣನ ದಾನಶೂರ ಅಂತ ನಾವು ಕರಿತೀವಿ. ಯಾಕೆ ಅವನನ್ನು ದಾನಶೂರ ಅಂತ ಕರಿತೀವಿ ಅಂತ ಮಕ್ಕಳು ನಾಟಕದಲ್ಲಿ ತುಂಬ ಚೆನ್ನಾಗಿ ಪ್ರದರ್ಶನ ಮಾಡಿದ್ದಾರೆ. ಹಾಗೆ ದಾನವನ್ನು ಎಷ್ಟರ ಮಟ್ಟಿಗೆ ಮಾಡಬೇಕು ಅನ್ನೋದು ಕೂಡ ನಮಗೆ ಇದರಿಂದ ಗೊತ್ತಾಗ್ತಾ ಇದೆ. ಮುಂದಿನ ಕಾರ್ಯಕ್ರಮ